कालभैरव कवचस्तोत्रम्। श्री देव उवाच। देवदेव महाबाहो भक्तानां सुखवर्धन, केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहना। तन्मे वद दयाधारा साधकाभीष्टसिद्धये, कृपां कुरु जगन्नाथ वद वेदविदां वर। श्री भैरव उवाच। गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परं, एष सिद्धिकरः सम्यक् किमिथो कथयाम्यहम्। महाकालमहं वन्दे सर्वसिद्धिप्रदायकं, देवदानवगन्धर्व किन्नर परिसेवितम्। कवचं तत्त्वदेवस्य पठनाद् घोरदर्शने, सत्यं भवति सान्निध्यं कवचस्तवनान्तरात्। सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं, साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा, विराट्पन्दः सुविज्ञेयं महाकालस्तु देवता। कालिका साधने चैव विनियोगः प्रकीर्तितः। श्मशानस्थो महारुद्रो महाकालो दिगम्बरः, कपालकर्तृका वामे शूलं खट्वाङ्गं दक्षिणे। भुजङ्गभूषिते देवी भस्मास्ति मणिमण्डितः, ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः। विपरीतरतां तत्र कालिकां हृदयोपरि, पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम्। एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं, नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः। अष्टाक्षरो महामन्त्रः सर्वशापरिपूरकः, सर्वपापक्षयं याति ग्रहणे भक्तवत्सले। कूर्चद्वन्द्वं महाकाल प्रसीदेति पदद्वयं, लज्जायुग्मं वह्निजाय स तु राजेश्वरो महान्। मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः, गद्यपद्यमयी वाणी गङ्गा निर्झरिता तथा। तस्य नाम तु देवेशी देवा गायन्ति भावुकः, शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरम्। महाकालपदं दत्त्वा महाबीजयुगं तथा, कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः। राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा, वेदादिबीजमादाय भगवान् तदनन्तरम्। महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च टद्वयं, ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरम्। महाकालस्यान्तभागे
स्वाहान्तमनुमुत्तमं धनं पुत्रं सदा पातु बन्धुदारा निकेतनम्। पिङ्गळाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः। इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत्। सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः। महाभीमः सदा पातु सर्वस्थानेषु वल्लभं काळी पार्श्वस्थितो देवः सर्वदा पातु मे मुखे। फलश्रुति पठनात् कालिकादेवी पठेत् कवचमुत्तमं शृणु यद्वा प्रयत्नेन सदानन्दमयो भवेत्। श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते। बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनाद्देवी भवेन्नित्यं महाकविः। कुमारीं पूजयित्वा तु यः पठेद्भावतत्परः न किञ्चिद् दुर्लभं तस्य दिवि वा भुवि मोदते। दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः। तत्र तत्र भयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीम्। श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत्तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। इति श्री रुद्रयामले महातन्त्रे श्री कालभैरव कवचस्तोत्रं सम्पूर्णम्।